श्रीगणेशाय नमः। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवचम्। अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौ तु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पतिस्तोत्रम्। अस्य श्री बृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्
नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरु स्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यास स्तोत्र। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम् एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम्
अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवच अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पतिस्तोत्रम् अस्य श्री बृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति नश्यति यः पूजयेत् गुरुदिने
पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेद्गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यासस्तोत्रम्। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः। को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्। एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं
लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति अथ श्री चन्द्रकवचम् अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं संशक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् अथ श्री बृहस्पतिस्तोत्रम् अस्य श्री बृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः अथ श्री गुरुस्तोत्रम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन
तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यासस्तोत्र। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः। को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्। एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे।
पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवच। अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरू मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पतिस्तोत्रम्। अस्य श्री बृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः।
स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यासस्तोत्र। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः। को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्। एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय
लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवचम्। अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पति स्तोत्रम्। अस्य श्री बृहस्पति स्तोत्रस्य गृत्समदऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः
वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यासस्तोत्रम्। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः। को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं। नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्। एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवचम्। अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम
सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौ तु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पति स्तोत्रम्। अस्य श्री बृहस्पति स्तोत्रस्य ग्रीष्मऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च
तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यासस्तोत्र। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः। को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्। एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवच। अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं
केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं चन्द्रस्य कवचं मुदा कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पतिस्तोत्रम्। अस्य श्री बृहस्पतिस्तोत्रस्य गृत्समदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घः श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं
न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यास स्तोत्र। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामित तेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः। को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं। नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवती सुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्। एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवती सुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवचम्। अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः
घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौ तु मे पातु स्कन्धौ पातु सुधात्मकः ऊरू मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पति स्तोत्र। अस्य श्री बृहस्पति स्तोत्रस्य ग्रीष्मदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं
गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यास स्तोत्र। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामित तेजसे। कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः। को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरम्। नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं। पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्। एवमुक्तास्तु मुनयः सर्व एव समीहिताः। प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम्। अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री चन्द्रकवच। अस्य श्री चन्द्रकवच स्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। सोमो देवता रं बीजं सं शक्तिः। ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरू मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु
जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पति स्तोत्र। अस्य श्री बृहस्पति स्तोत्रस्य ग्रीष्मदर्षिः अनुष्टुप् छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरु स्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यास स्तोत्र। तस्मै भगवते नित्यं नमः सत्याय धीमते
पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम् एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुता अथ श्रीलक्ष्मीनारायणाष्टकम् आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति अथ श्रीचन्द्रकवचम् अस्य श्रीचन्द्रकवच स्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप्छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् अथ श्री बृहस्पतिस्तोत्रम् अस्य श्री बृहस्पतिस्तोत्रस्य
ग्रीष्मदर्षिः अनुष्टुप्छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यासस्तोत्रम्। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम्
एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्। अथ श्रीलक्ष्मीनारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्रीचन्द्रकवचम्। अस्य श्रीचन्द्रकवच स्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप्छन्दः सोमो देवता रं बीजं सं शक्तिः ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा। कवचं शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौ तु मे पातु स्कन्धौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु शशन्धरः मृगाङ्को जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अथ श्री बृहस्पतिस्तोत्रम्। अस्य श्री बृहस्पतिस्तोत्रस्य गृत्समदऋषिः अनुष्टुप्छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घ श्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः
सुरार्च्यः कुम्मलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद्वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरोः। अथ श्री गुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चितश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पादं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमतीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्राप्तेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च प्रत्यक्षं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। अथ श्री व्यासस्तोत्रम्। तस्मै भगवते नित्यं नमः सत्याय धीमते पाराशर्याय मुनये व्यासायामिततेजसे कृष्णद्वैपायनः साक्षात् विष्णुरेव सनातनः को ह्यन्यस्तत्त्वतो रुद्रं वेत्ति तं परमेश्वरं नमः कुरुध्वं तं ऋषिं कृष्णं सत्यवतीसुतं पाराशर्यं महात्मानं योगिनं विष्णुमव्ययम् एवमुक्तास्तु मुनयः सर्व एव समीहिताः प्रणेमुस्तं महात्मानं व्यासं सत्यवतीसुतम्।